साक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। अद्य श्लोकः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः इति। वेदः वैद्यः इति विषये गतदिने चर्चितमासीत्। वेदः नाम वेद्यः, वेद्यः नाम जिसको हमें जानना चाहिए, यत् ज्ञातुम योग्यः, वेदितुम योग्यः वेद्यः, जानने के लिए जो योग्य है वही वेद्य है। पुनः वैद्यः, यह सर्वं जानाति सह वैद्यः, जो सब कुछ जानता है उसको वैद्य कहते हैं। यह वेत्ति सर्वं शास्त्रम अथवा आयुर्वेद शास्त्रवित् इति वैद्यः, आयुर्वेद शास्त्रवित्। सः अपि बहुविधः अस्ति। रोगहरः, विषहरः, शल्याक्रः इत्यादि इत्यादि। तत्र वैद्यानामपि विभागः अस्ति। पुनः वैद्यः नाम चिकित्सकः, कोई चिकित्सकः इत्यापि तत्र उच्यते। पुनः तद्विषये बहु चर्चितं गतदिने वैद्यः इति विषये। अद्य सदा योगी इति अग्रिमं नाम, पुनः वीरः इति अस्ति। अधुना सदा योगी इति शब्दं स्वीकृत्य चिन्तयामः। सदा योगी, योगी इति शब्दस्य विषये किं श्रुतम् अस्ति, क्या क्या सुने हैं। योगी, कः योगी भवति? तत्र योगः इति, तत्र योगः इति शब्दः श्रुतः। योगः इत्युक्ते किंचिदस्ति, कुछ है, किमपि श्रेष्ठम् अस्ति, कुछ श्रेष्ठ चीज है। तत् यः जानाति सः योगी, योगः यस्य अस्ति सः योगी। द वन हू हैव योगा ही इज योगी इति। योगः यस्य अस्ति सः योगी। तर्हि योगः इति शब्दस्य अर्थः संयोगः, संयोग जिसका है वो योगी, सः योगी। संयोगः यस्य अस्ति, केन सह संयोगः इत्युक्ते परमात्मना सह संयोगः यस्य अस्ति, योगः यस्य अस्ति सः योगी इति श्रुतमस्ति। तदेव योगी नाम यः नित्यं तत्र योगः भवति इति। तदेव भगवद्गीतायां कर्मयोग, ज्ञानयोग, भक्तियोग इत्यादि इत्यादि तत्र उच्यते। कर्मयोग इत्युक्ते कर्मणा भगवतः संबंधः यद भवति तत् कर्मयोग। कर्म से भगवान का संबंध होता है, वो कर्मयोग है। यथा अस्माकं दिननित्य कार्यं कर्तव्य रूपेण, तत्र आहारार्थं कर्म कुर्याद निन्द्यम् इति एकः श्लोकः भवति। आहारार्थं किमर्थं कर्म कर्तव्यं, हम क्यों काम करते हैं, उद्योगं किमर्थम्, अत्र क्रियाः किमर्थं करणीयाः, काम क्यों करना है, कर्तव्यं किमर्थम् अस्ति, कर्तव्य क्यों है। अत्र जगति बहवः कर्तव्याः सन्ति, सर्वेषामपि बहुविध कर्तव्याः। कर्तव्यं किमर्थं करणीयम्, आहारार्थं करणीयम्, आहार के लिए, भोजनार्थं कर्तव्यं करणीयं। तदपि कीदृशं कर्म, अनिन्द्यं, निंदा निंदा जिसका निंदा ना हो वैसे कर्म। कस्य कैः अनिन्द्यं भवेत्, किन किन लोगों से अनिंद्य होना चाहिए। शास्त्रज्ञैः ऋषिभिः ज्ञानिभिः अनिन्द्यं कर्म कर्तव्यं। ज्ञानियों से जो निंदा योग्य कर्म नहीं है वैसे कर्म को करना चाहिए भोजन के लिए, भोजनार्थम। तर्हि किमर्थं भोजनं करणीयम् इति चेत् कुर्यादाहारं प्राणसंरक्षणार्थं भोजनं करणीयम्। प्राणस्य रक्षा भवेत्, अतः भोजनं करणीयम्। किमर्थं प्राणरक्षा भवेत्, प्राणरक्षा तत्त्वजिज्ञासनार्थं, प्राणरक्षणं तत्त्वजिज्ञासार्थं भवेत्। तत्वं जिज्ञास्यं, तत्वं किमर्थं जिज्ञासितव्यं, तत्व को क्यों जानना है, ये न भूयो न दुखम, फिर से दुख ना हो इसलिए तत्व जिज्ञासा
करना है। एवं तत्र योगः इति अत्र अस्ति, कर्मयोगः इति। वयं भोजनार्थं कर्म कर्तव्यम्, आहार के लिए कर्म करना है। तत्तु कथं? अ, जीव संरक्षणार्थं भोजनं कर्तव्यं। जीव संरक्षणेन जीव संरक्षणं किमर्थं कर्तव्यं? तत्त्वजिज्ञासनार्थं। तत्त्वं ज्ञातुं जीव संरक्षणं कर्तव्यं। तत्त्वं किमर्थं वेदितव्यं? येन भूयः पुनः दुःखं यथा न भवेत् तथा इति अस्ति। अस्तु, पुत्रः रोदिति मातरः मातुः हस्ते दत्तवान् अस्मि। अस्तु, अतः योगी इति शब्दस्य कर्मयोगः, ज्ञानयोगः, भक्तियोगः इत्यादि श्रुतमस्ति। तर्हि सदा योगी इति अत्र उच्यते। सदा सर्वदा योगी, सर्वदा युक्तः, द वन हू तत्र युक्तः, युक्तः इति योगी। अधुना सदा आविर्भूत स्वरूपत्वात् सदा योगी इति अत्र उच्यते। सदा आविर्भूत स्वरूपत्वात्, आविर्भूत होता है। आविर्भूतः इत्युक्ते सदा प्रत्यक्ष रूपः इति कारणात् सः सदा योगी इति अत्र उक्तमस्ति भाष्ये। अधुना एकवारं सदा योगी इति शब्दः कुत्रापि लभ्यते वा कोशे इति पश्यामि। सदा क्षम्यतां सदयोगी विष्णुः सदयोगी अस्ति तत्पर्यं तद् भवितुम् अर्हति यत् सः सर्वदा ऋतं योगियाम् अनुसरति, कदापि ऋतम् अयोग्यं न अनुसरति, न विवहति, न चिन्तयति। एतदपि सम्यक् एवमपि चिन्तयितुं शक्यते। पुनः वयं योगी, अधुना अहं कः अस्मि, कः योगी अस्मि? किमपि योगः एव मयि नास्ति। अतः कदाचित् अहं कर्मयोगम् अनुसरामि, तर्हि अहं योगी भविष्यामि। कर्मयोग को अच्छे तरीके से पालन करूंगा तो कर्मयोगी बन जाता। किंतु अधुना अहं योगी नास्मि, सदा योगी नास्मि अहम्। अहं तो अल्पकाले तत्र योगी अस्मि, योगी नास्मि इति भवति। किंतु सर्वदा अद्यापि योगी, श्वः अपि योगी, परश्वः अपि योगी अस्ति कश्चन इति तथापि वक्तुं शक्यते। पुनः वस्तुतः योगी कः अस्ति? एषः एव। यदि योगः इति तत्र तत्र सर्वेषां योगः केन सह अस्ति? सर्वेषां योगः, सर्वस्मिन् योगः, सबके योग, सर्वेषां योगः, पुनः सर्वदा योगः कस्य केन सह अस्ति? अधुना वयं तु 21 शतमाने स्मः इति वदन्ति। हम 21वें शताब्दी में 21 शतमाने स्मः। अधुना वयं येन युक्ताः, जिससे हम युक्त हैं, तेनैव तत्र बहु शतमान पूर्वं ये आसन् ते अपि केन युक्ताः? तत्र शतशतमान पूर्वम् इत्युक्ते सहस्रमान, 1,000 पूर्वम् अथवा 2,000 पूर्वं यदि पश्यामः, अथवा 1,00,000 वर्षात् पूर्वम् इति पश्यामः, तदा ये आसन् ते केन युक्ताः, किससे जुड़े थे? सर्वदा एकः तत्र आसीत्, एकेन सह युक्तिः आसीत्, एक से जुड़ाव था। यथा सूत्रे मणिगणा इव इति उच्यते, तथैव सूत्र में मणियों जैसा, यथा एकमेव सूत्रं सदा तत् योगी एव भवति। सूत्रम् एकस्मिन् हारे, तथैव संपूर्ण जगति सदा यः युक्तः अस्ति सः सदा योगी इत्यपि वक्तुं शक्यते। अथवा सर्वदा यः भवति, सर्वत्र भवति, सर्वैः साकं यस्य योगः अस्ति सः योगी, सदा योगी इति। अधिकं तात्विकं चिन्तनं कर्तुं कष्टमस्ति।
कोशे किमपि लभ्यते चेत् वदामि। सदा इति एकः शब्दः अस्ति। सदा नाम सर्वस्मिन् काले, इन् एव्री टैम्, सर्वस्मिन् काले। ह्यो गते नागते अन्हि, ह्यः गते, ह्यः इत्युक्ते एस्टर्डे, गते न आगते अहनि श्वः, ह्यः गते नागते अहनि श्वः। यद् दिनं नागतं तत्तु श्वः, यद् गतं दिनमस्ति तत्तु ह्यः। श्वः परश्वस्तु परे अहनि, तदा तदानीं युगपदे एकदा सर्वदा सदा। तदा इति किमपि अस्ति, सर्वदा सदा इति तत्र समानार्थकपदाः सन्ति। सदा सर्वदा इति, सदा इति शब्दस्य पुनः सर्वस्मिन् काले, सादशः सर्वस्मिन् काले इत्यर्थः। अव्ययम् अस्ति सदा, सर्वस्य वा सः इत्यपि सर्वदा, सर्वदा सर्वस्य वा सः इत्युक्ते सर्वस्य अस्ति सः इति। तदेव सदा इति शब्दस्य सदानन्दः, सदा एव्री टैम् हैप्पी, सदानन्दः, सदादः, सदा प्रयच्छति इति, द वन हू गिव्स एव्री टाइम, सदादः। पुनः सदा गतिः, सदा गति, पुनः सदा चलति इति, पुनः एवर्लास्टिंग इति वदन्ति खलु, सदा गतिः। पुनः सदा तोय, सदा नीर, एवमेवं तत्र सदाष्पः इति किमपि अस्ति, तस्य कोकोनट ट्री इति वदन्ति सदाष्पः। सदा पुष्प, एवर फ्लवरिंग इति। सदा नर्तः, अ काइंड ऑफ बर्ड, द वैक्टेल इति किमपि अस्ति। सदालः, बिल्व ट्री, सदालः। सदा भव्य, सदा योगिन्, एन एपिथेट ऑफ कृष्ण, सदा योगी। सदा शिवः इत्यपि अस्ति, सदा शिवः, सर्वदा शिवः इति। सदा, always, ever, every time, continuously, preceptually इति किमपि अस्ति। पुनः सर्वस्मिन् काले इति अस्ति तत्र सदा इति शब्दस्य अर्थः। योगी इति शब्दं, सदा योगी इति एकत्र अस्ति। सदा सर्वस्मिन् काले योगी विष्णुः, सर्वस्मिन् काले योगी, एव्री टाइम ही इज योगी विष्णुः इति त्रिकाण्डशेषः। हरिशयने मधुमांस वर्जन फलभागी यथा, सदा मुनिः सदा योगी मधुमांसस्य वर्जनात्। ओ, मधुमांसस्य वर्जनात्, मधु यः न खादति, मांसं न खादति, स एव सदा योगी भवितुमर्हति इति। एवं किमपि खादति वर्जनात् इति अत्र अस्ति, कस्मिन् सन्दर्भे एतत् स्वीकर्तव्यम् इति द्रष्टव्यम्। निराधीर् निरुगोजस्वी, निराधीः नीरुगोजस्वी विष्णुभक्तश्च जायते। ओ, इत्युक्ते विष्णुभक्तः भवितुं तत्र सदा योगी इति भक्तार्थमपि प्रयोगः कृतः, विष्णोः कृते अपि प्रयोगः कृतः इति। सदा योगी इति विषये किञ्चिदस्ति। केवलं योगी इति शब्दं पश्यामः। योगी शब्दः किं वदति? योगिन् ओन्ली, तत्र योगी इति शब्दे अपि बहु न दृश्यते। योग इति शब्दे बहु दृश्यते। योगः, योगः सन्नहनो सन्नहन
उपायध्याय ध्यान संगतिः युक्तिषु भोगः सुखे स्त्र्यादि भृतावहेश्च फण फणकाययो इति समानार्थक शब्दः अभिहारः इति अस्ति। योगः इति शब्दस्य सन्नहनम् इत्युक्ते रेडी बीइंग रेडी इति योगः। उपायः इति एकः अस्ति, उपायः ऐडिया इति योगक्रिया। योगसन्नहनोपायः, सन्नहनम् उपायः ध्यानमपि योगः इति उच्यते। संगतिश्च योगः, संगतिः तत्र किं वदन्ति संगतिः इत्युक्ते? संगतिः इंग्लिश भाषायां तत्र युक्तिः इत्यपि एकः अर्थः अस्ति। युक्तिः इत्युक्ते तत्र थिंकिंग इति वा नास्ति, युक्तिः। पुनः योगः, रूल ऑफ ग्रामर, द वर्ड योगा in this sense is very frequently found used in the Mahabhashya of the frequent segments. Ayam yoga shakhyo akartum कान्यस्य योगस्य प्रयोजनानि शास्त्रकृते योगश्च। एवं बहुत्र योगस्य प्रयोगः कृतः। योगशब्दस्य योगः युज् धातुः इति अस्ति। सन्नहनः स्वीयान् गुणान् प्रविततान् प्रवदंस्तदासौ तां प्रेमदामनुचकार च योगयुक्तः। इत्युक्ते प्रेम इति एकः अर्थः अस्ति योग इति शब्दस्य। योग सदा योगी सदा प्रेमी इत्यपि अर्थः भवितुमर्हति। स्वीयान् गुणान् प्रविततान् प्रवदंस्तदासौ, स्वीयान् गुणान् प्रविततान् प्रवदंस्तदासौ तां प्रेमदामनुचकार योगयुक्तः। सम्यक् न ज्ञातम्, अग्रे गच्छामि। योगयुक्तः प्रेमयुक्तः इत्यपि अर्थः अस्ति। योगयुक्तः इत्युक्ते योगी नाम प्रेमी इत्यपि अर्थः इति तट्टीकायां नीलकण्ठः एवं चिन्तयति। छलम् इति मनुः, तत्र अस्य प्रमाणं योगदान शब्दे द्रष्टव्यम्। अपूर्वार्थ संप्राप्तिः योगः। योगः इति शब्दस्य अपूर्वार्थ, पूर्वं यत् न लब्धं तादृशं प्राप्तमस्ति। सदा योगी इत्युक्ते पूर्वं किमपि आसीत्, किम् आसीत्, एतदेव आसीत्, तदेव अपूर्वार्थ संप्राप्तिः। वपुस्थैर्यं, शरीरस्य स्थैर्यम् इत्यपि योगः इति अपि वदन्ति। यथा प्रयोगः विष्कम्बादिः, भेषजम् औषधम् अपि योगः। विश्रब्धघातकः द्रव्यं कर्मणं नैयायिकः धनम् अपि योगः इति तत्र कदाचित् प्रयोगः जायते। इत्युक्ते युज्यते इति अर्थे, वो युक्त हो जाता है, हमसे जुड़ा रहता है, एवं अर्थे। चारः सूत्रमपि योगः इति। येन वाक्यं युज्यते सः योगः, जिससे वाक्य जुड़ता है उसको भी योग कहते हैं। यथा तैलम पिबेत् चामृत वल्लिनिम्ब हिंस्राभयावृक कपिपलिभिः। अत्र किं योगानां नामे, अथ 27 योगानां नामानि यथा विष्कम्ब प्रीति इत्युक्ते योगः इति तिथि वार नक्षत्र योग करण इति अस्ति। योगः इति अत्र सूर्यः पूर्वस्मात् उपरि, तत्र सूर्यस्य गतिः चंद्रमसः गतिः द्वयोः योगः भवति। सूर्य की गति और चंद्र की गति का दोनों को योग करके
एक योग निकालते हैं, एकः योगः ज्योतिषे स्वीकुर्वन्ति, तत्तु योगः इति उच्यते। वज्रश्चासृक् व्यतिपातो वरीयान् इति एवं तत्र बहवः योगाः सन्ति। शेषा यथार्थानामनु अस्तु, योगः इति विषये बहु अस्ति। योगी सदा योगी, सर्वदा यः युक्तः भवति सः सदा योगी, जो युक्त रहता है अस्माकं हृदये भवति, दुष्टेषु अपि भवति शिष्टेषु अपि भवति। यथा दुष्टेषु युक्तः कः अस्ति, दुष्टेषु अपि सैव शक्तिः अस्ति या शक्तिः अत्र विद्यते। अतः एव दुष्टाः अपि पश्यन्ति, दुष्टजन भी देखते हैं, शिष्टाः अपि पश्यन्ति। तत्र पक्षपातः नास्ति, प्राणिनः अपि पश्यन्ति, पक्षिणः अपि पश्यन्ति, तत्र पक्षपातः नास्ति। शरीरानुगुणं तस्य शक्तिः भिन्न भिन्न रूपेण प्रयुक्तं भवति। एकः एव शक्तिः सन्दर्भानुगुणं भिन्न भिन्न रूपेण दृश्यते, सदा सर्वदा भवति। बाल्येऽपि कश्चन भवति, यौवनेऽपि कश्चन भवति, वार्धक्येऽपि कश्चन भवति, सर्वदा यः योगी युक्तः अस्ति। क्षम्यताम् अस्मिन् यदा एकः पुरुषः एकस्मिन् नियोगे उद्योगः भवति, सः सर्वदा उद्योगी भवितुं न शक्नोति, श्रान्तिम् अनुभवति। किन्तु विष्णुः तस्मिन् योगे नियोगे सर्वदा उद्योगी अस्ति, अतः सः सदा योगी आम् अस्ति। सत्यम्, आम् सत्यम्। यदा एकस्य उद्यमः योगः, अस्माकं योगः एकस्मिन् समये एकस्य व्यक्तेः कृते एकदा भवितुम् अर्हति। यथा अहम् अत्र 8 नववादनपर्यन्तं मम योगः भवतां साकम् अस्मिन्नेव काले, इसी समय एतस्मिन्नेव काले तदपि किञ्चिदेव भवति, बहु योगः नास्ति अत्र। शरीरात् साक्षात् दर्शनं नास्ति, साक्षात् सम्भाषणम् इति नास्ति, यन्त्रमाध्यमेन किञ्चित् योगः भवति अत्र। किञ्चित् योगः किञ्चित् कालीनः योगः भवति। वयम् अल्पाः अंशाः, भगवदंशः इति वदन्ति खलु, ममैवांशो जीवलोके जीवभूतः इति। एकः अंशः अन्येन एकेन अंशेन सह योक्तुं शक्नोति, किन्तु सदा सर्वदा योगः तस्यैव भवति, सदा योगी इति। अग्रे वीरः इति, वीरान् हन्ति इति वीरः। वीरः धर्मत्राणाय वीरान् असुरान् हन्ति इति वीरः। वीराः धीराः इति केचन असुराः अपि भवन्ति, असुरजनाः अपि वीराः भवन्ति। वीरान् हन्ति इति वीरः। वीरः, वीर इति शब्दस्य कः अर्थः? माया विद्यायाः पतिः माधवः इति अग्रे अस्ति माधवशब्दस्य। वीर इति शब्दं पश्यामः। वीर, वीर इति नवरसेषु एकः रसः वीररसः इति। वीररसः यथा बहु तत्र नवरसाः सन्ति, तत्र शृङ्गार हास्य करुण रौद्र वीर भयानक बीभत्स अद्भुत शान्त इति नवरसाः। तत्र वीररसः इति, यथा रामः वीररसयुक्तः अस्ति, वीररसयुक्तः। वीररसयुक्तः अस्ति। पुनः अन्ये अन्ये तत्र कृतयः, यथा अर्जुनः महावीरः इति वदन्ति। वीरः, वीररसः, शूरः इत्यपि अर्थः अस्ति। अत्र पुल्लिङ्गस्य शब्दः उत्साहवर्धनो वीरः। उत्साहं यः वर्धयति सः वीरः। कारुण्यं करुणाग्रहण, यथा कारुण्यं करुणा भवति,
तत्र घृणा कृपा दया अनुकंपा स्याद् अनुक्रोशप्यथो सः इति उत्साहवर्धनो वीरः इति उत्साहस्य यस्य वर्धनं भवति सः वीरः इति बहु उत्साहः भवति अतः एव तत्र तत्र वीर्यम् अपेक्षते वीरः भवेत् इति अस्ति तत्र किमपि कर्म भवतु अहं कर्तुं शक्नोमि अहं करोमि इति तादृशं वीर्यं भवेत् अस्माकं सर्वदा न भवति तत्र वीरः इति पुनः वीरः शूरः शूरो वीरश्च विक्रान्तो जेता विष्णुश्च जित्वरः संयुगिनो रणे साधुः शस्त्राजीवादयस्त्रिषु इति एकं शूरः इति एकः शब्दः अस्ति वीरस्य पुनः विक्रान्तः विक्रमः यस्य भवति जेता विजयं यः प्राप्नोति जिष्णुः इत्युक्ते जिष्णुः जेता जित्वरः इत्यादि अत्र नामानि सन्ति वीर शौर्यमुद्यमः शौर्यम् इत्यपि अस्ति पुनः स्फायितम् अजेर्विभावः वीरधातोरन्तस्थ विकारान्तु दर्शनादत्र लिखितः वीरः वीरयतीति वीरः वीरयति इति वीरः विशेषण ईरति दूरीकरोति शत्रून् यः शत्रून् दूरीकरोति सः वीरः इत्यपि शब्दः अस्ति वीर इगुप शव्यताम् अहमपि किञ्चित् वक्तुं शक्नोमि वदतु वदतु प्रायशः सत्यं भवति यः सत्यमार्गं वैरोधं करोति यः वैर्य अस्ति किन्तु यः वैरी अस्ति किन्तु यः सत्यमार्गे एकदृष्ट्या अनुसरति सः वीरः अस्ति वीर वैरी इति द्वयोः किञ्चित् भिन्नमूलं स्यात् समान शब्दस्यैव विकारः इति वक्तुम् अहं न जानामि किन्तु दृष्ट्वा वक्तव्यं स्पष्टतया वक्तुं न शक्नोमि धन्यवादः वीरतरो भवान् निर्जिता यत्त्वया वीरान्मानो रुद्र भामितो तत्र वीरान् विक्रान्तान् वीरैः तत्र वीरशब्दस्य उल्लेखाः बहवः सन्ति वीराचार विशिष्टः कुलाचाररतो वीरः कुलसंगी सदा भवेत् संविदा सेवनं कुर्यात् सोमपानं महेश्वरी सर्वथा कुरु देवी वीरश्चोद्धत मानसः इत्युक्ते कुलाचाररतो वीरः सः कश्चन कुलाचाररतो वीरः इति एवं वदन्ति वीरशब्दस्य प्रयोगः अन्य समये कृतः भस्माङ्गधूसरो वीरः तत्र शिवस्य कृते अपि उक्तमस्ति वीरशब्दः सिद्धमन्त्रो भवेद्वीरो न वीरो मद्यपानतः वीरः न भवेत् मन्त्रसिद्धौ वीरः भवेत् इति कलौ तु भारते वर्षे लोका भारतवासिनः गृहे गृहे सुरां पीत्वा भारतवासिनः कलियुगे तत्र गृहे गृहे सुरां पीत्वा वर्णभ्रष्टा भवन्ति गृहे गृहे सुरां पिबन्ति वर्णभ्रष्टाः भवन्ति इत्युक्ते चातुर्वर्णेन भ्रष्टाः भवन्ति इत्युत्पत्ति तन्त्रम् इत्युक्ते वीरः कस्मिन् भवेत् सिद्धमन्त्रो भवेद्वीरो यस्य मन्त्रसिद्धः भवति सः वीरः भवति न वीरो मद्यपानतः इति दिव्यवीरमयो भावः कलो नास्ति कदाचन वीरमयो भावः
खलु कदापि दिव्यवीरता कदापि नास्ति इति। दिव्यवीरमयो भावः इति। अत्र किं वीर्यमस्ति तत्र वीरान् हन्ति इत्युक्ते दिव्यवीराः नास्ति, एते असुराः इत्येव। केवलं भावेन मन्त्रसिद्धिर्भवेन् नृणाम्। केवलं पशुभावेन मन्त्रसिद्धिर्भवेन् नृणाम्, दिव्यवीराः न भवन्ति इति। पुनः करवीरः इति कश्चन पुष्पः अस्ति, करवीरपुष्पः इति। करे वीररूपेण तिष्ठति इति वा, अथवा इति वीरः शब्द टीकायां, वीरः शब्द टीकायां यज्ञाग्निः, यज्ञस्य अग्निः इत्यपि तत्र वदन्ति। यज्ञस्य अग्निः वीरः, वीरः श्रेष्ठः। वीरो अमृतं वीरं कृण्वीतमर्त्य, वीरः कर्मणि समर्थः। वीरः नाम कर्मणि समर्थः, कार्य में यह समर्थ, जो समर्थ, the one who समर्थ। वीराय सुष्वय उलोकं दाता वसु, वीराय यज्ञादि कर्मसु दक्षाय, यज्ञादि कर्मसु दक्षः यः अस्ति सः वीरः। प्रेरयिता, दाशुष वीराय प्रेरयित्रे, वीरः तत्र यज्ञाग्नो भरतः वीरः। अवीरा, स च वीरः, स च वीरः दानवीरो धर्मवीरा दयावीरो बुद्धवीरश्चेति चतुर्विधः। दानवीरः, धर्मवीरः, दयावीरः, बुद्ध बुद्धवीरः इति चतुर्विधः इत्यपि एवं बहु वीरशब्दस्य अर्थाः सन्ति। अत्र मुख्यरूपेण अत्र वीरः, वीरान् हन्ति इति वीरः। अत्र वीरः इत्युक्ते वीरसदृशाः महाराक्षसाः। वीरान् इत्युक्ते वीरस्य वीरः इति, वीराणां वीरः। वीरः सर्वान् हन्ति, वीरः सर्वान् हन्ति, वीरमपि हन्ति, महावीरः, वीरवीरः इति। तत्र विष्णुः इति अस्ति वीरशब्दस्य। नर्तकः, अग्निः, यज्ञाङ्गः, एवं वीरशब्दस्य बहवः अर्थाः सन्ति। वीरतरुः, वीरपट्टः, वीरपानम् इत्यपि तत्र भिन्न भिन्न वीरशब्देन सह उक्त्वा युज्यते। यथा वीर आम्लः, अ काइंड ऑफ सोरल, वीर आम्लः। वीर आशंसनम्, वीर आसनम्, वीरासनम् इत्युक्ते अ काइंड ऑफ पोस्चर इति वीरासनम्। पुनः वीर ईशः, वीरेशः, वीरेश्वरः, वीर उज्झः, वीरकीटः, वीरकीटः एन इंसेक्ट इन इंसैनिफिकेंट, और अहं पठितुं न शक्नोमि। वीरजयन्तिका, वीरतरुः, वीरधन्वन्, वीरपट्टः, वीरपानम्, एन exciting or refreshing drink taken by soldiers, either before or after a battle, इति वीरपानम् इति उच्यते। तस्य पानस्य शक्तिः भवितुं पिबन्ति तत् वीरपानम्। वीरबाहुः, यस्य बाहुः वीर युक्तमस्ति, विष्णुः इति। वीरभद्रः शिवः, वीरमुद्रिका, वीररजस्, वीररसः इत्येवमेवमेवमेवमेवं तत्र वीरशब्दस्य बहवः अर्थाः सन्ति। तत्र वीरः इति वीरान् हन्ति, राक्षसान् हन्ति। अस्तु, माधवः इति अस्ति अग्रे शब्दः।
तद्विषये श्वः पश्यामः वा? वीरः नष्टाग्नि ब्राह्मणः, वीरान् हन्तीति वीरः, नष्ट अग्नि ब्राह्मणः। ओ यस्य अग्नि उपासना नित्यं ब्राह्मणः करणीयः इति अस्ति। यस्य अग्निः नष्टः अस्ति, यः अग्निं न उपासते एकं दिनं दिनद्वयम् इति, सः वीरः इति। वीरमपि नष्ट अकरोत्। त्रिणः प्रमादादिना कारणान्तरेण वा अग्निर्नष्टो निर्वाणः स्यात्, स वीरहो उच्यते। उसको वीरः कहते हैं। अग्निः तस्य नष्टः चेत् वीरयति शौर्यं कारयति इति वीरः। शौर्यं कारयति, शौर्ये इत्यस्मात् चुरादि प्रेरणे इत्यादि। यज्ञाग्निः तं हतवान् इति क्वापि वीरः इति भरतः। वाजसनेय संहितायां नरकाय वीरहणं नष्टाग्निं शूरं वा इति। विष्णुः यथा वीरः माधवो मधुः इति विष्णुसहस्रनामे वीरहन्तरी, वीरान् हन्ति इति वीरः। अस्तु, भवतु। महावीराः तत्र इति तान् हन्ति, राक्षसान् हन्ति इति वीरः। माधवः इति अग्रे अस्ति। माया विद्यायाः पतिः माधवः। धवः इत्युक्ते पतिः। मायायाः विद्यायाः पतिः माधवः। मा विद्या च हरेः प्रोक्ता। विद्या मा इति शब्दः हरेः विद्या प्रोक्ता। तस्याः ईशो यतो भवान्, तस्याः विद्यायाः माः ईशः अस्ति, तस्मात् माधव नामासि। तस्मात् माधव नामासि। धवः स्वामीति शब्दितः। धव इति शब्दः स्वामी इति शब्दितः इति हरिवंशे अस्ति। यथा मधुपरां माधवः, माया विद्यायाः पतिः माधवः इति अस्ति। भवतु, एतावत् चिन्तितमस्ति। क्षम्यतां, यत् वीरः विषये मया ज्ञातम् एषः अस्ति यत् वीरः वीरे संशयः नास्ति। वीरः उदाहरणार्थं रस, यदा वयं रसः विषये यदि अम्लः अस्ति, केवलम् अम्लः अस्ति, देवान्दवः नास्ति, मिश्रितः नास्ति। तिन्तिरिणी अम्लवीरः अस्ति, किन्तु नारङ्गफलं किञ्चित् तद्रसः नास्ति। रसः इति शब्दस्य यथा उदाहरणार्थं नारङ्गफलं किञ्चित् अम्लः अस्ति, किञ्चिदपि मधुरम् अस्ति, किन्तु तिन्तिरिणी केवलम् अम्लः अस्ति। अतः वयं वक्तुं शक्नुमः यत् तिन्तिरिणी अम्लवीरः अस्ति। वीर इति शब्दस्य जिह्वायाः सम्बन्धः। तत्र रसः द्विविधः भवति। एकः नवरसाः, एकं षड्रसाः इति द्विविधरसाः तत्र उच्यन्ते। एकः रसः तत्र जिह्वायां यद्भवति सः रसः, किन्तु द्वितीयः नवरसाः यद्भवन्ति तत्तु भावनायां मनसि यद्भवति सः रसः भवति। यथा शृङ्गार इति मनसि कश्चन भावना भवति, सः रसः। तद्दृष्ट्वा तत्र शृङ्गारः इति। हास्यम् इति एकः रसः, मनसि सन्तोषः यत्र उत्पद्यते तत् हास्यरसः इति। एवं मनसः आस्वादनं यद्भवति तत्तु नवरसाः, जिह्वायाः यद् आस्वादनं भवति ते षड्रसाः। तर्हि द्वयोः तत्र एतत् युक्तिः सम्यक् न ज्ञायते। कथं वीर आम्लः इति वक्तुं शक्यते। एवं प्रयोगः भवति, यथा आम्लरसः बहु वीररूपेण आगत्य आक्रमणं करोति चेत् वीर आम्लः,
वीरलवणम् आम् इत्यपि वक्तुं शक्यते। बहु पराक्रमरूपेण लवणं वीरलवणम् आगत्य शरीरे रोगान् नाशयति इति आम् आम् तथा कर्तुं शक्यते। अस्तु भवतु, अधुना धन्यवादः। समापयामः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।